व्याख्यामुद्रां करसरसिजैः पुस्तकं शङ्खचक्रे बिभ्रद्भिन्नस्फटिकरुचिरे पुण्डरीके निषण्णः अम्लानश्रीरमृतविशदैरंशभिः प्लावयन्माम् आविर्भूयात्तनघमहिमा मानसे वागधीशः कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। संस्कृतशौर्यम् इति आमुखपटले सम्बद्धाः समेऽपि विद्वांसः समेऽपि जिज्ञासवः छात्राः सहृदयाः सज्जनाः एतस्य संस्कृतशौर्यम् इति आमुखपटलस्य संस्थापकः प्रबन्धकश्च डॉक्टर राजकुमारः समेषां स्वागतं वर्तते एतस्मिन् महाभाष्यव्याख्याने। मान्याः, साम्प्रतं महाभाष्यस्य पंचमाध्यायस्य द्वितीयपादस्य व्याख्यानं प्रचलति। अद्य परोवर परम्पर पुत्रपौत्रमनुभवति समां समां विजायते आगवीनः शालीनकौपीने अधिष्ठाकार्ययोः एतेषां सूत्राणां विचारः भवति। अत्र काशिका ग्रन्थे एतस्य सूत्रस्य अर्थात् परोवर परम्पर पुत्रपौत्रमनुभवति इति विषये अत्र काशिकाकारः एतस्य व्याख्यानं प्रतिपादयति। परोवर परम्पर पुत्रपौत्र इत्येतेभ्यः द्वितीया समर्थेभ्यः अर्थात् द्वितीयान्तेभ्यः अनुभवति इत्येतस्मिन् अर्थे ख प्रत्ययः भवति। अत्र परोवर इति यः शब्दः वर्तते तत्र परस्य उत्वं प्रत्ययसंयोगेन निपात्यते। अत्र परांश्च अवरांश्च अनुभवति इति अत्र एतस्य विग्रहः भवति। तो परांश्च अवरांश्च अनुभवति इति विग्रहे अत्र अनेन सूत्रेण ख प्रत्ययस्य इन इति आदेशे अत्र अवरस्य आदौ उत्ते गुणे च कृते सति परोवरेणः इति रूपं जायते। एवं परपरतराणां च परम्पर भावः निपात्यते। परांश्च परतरांश्च अनुभवति इति परम्परेणः अत्रापि परांश्च परतरांश्च अनुभवति इति विग्रहः। अत्र परपरतर इत्यनयोः स्थाने परम्पर इति आदेशः निपातनात् भवति। ख प्रत्यये कृते सति परम्परेणः इति रूपं जायते। एवं पुत्रपौत्रान् अनुभवति। पुत्राश्च पौत्राश्च इति पुत्रपौत्राः पुत्रपौत्रान् अनुभवति इति पुत्रपौत्रेण अत्रापि ख प्रत्ययः भवति। अत्र परम्पर शब्दः विनापि प्रत्ययेन दृश्यते। सामान्य रूपेणापि यथा मंत्री परंपरा मंत्रं भिनत्ति इति मंत्री परंपरा तच्छब्दान्तरमेव अत्र दृश्यते। येन रूपेण तस्य ज्ञानं करणीयं भवति। तो काशिका ग्रन्थे एवं रूपेण तस्य सूत्रस्य विषये विचारः भवति। अत्र भाष्यकारः तस्मिन् सूत्रे कथं विचारयति तत् वयं पश्यामः। परवरोति किं निपात्यते इति प्रथमः प्रश्नः वर्तते। यत्
यतोहि अत्र सूत्रे परोवर इति शब्दः, परम्पर इति शब्दः, पुत्रपौत्र इति शब्दः, एते शब्दाः अत्र दत्ताः सन्ति। अतः प्रश्नः भवति भगवतः भाष्यकारस्य परोवरेति इत्यत्र निपातनं किं भवति? अत्र वार्तिककारः कथयति परोवरे परस्य उत्ववचनम्, परोवरेति परस्य उत्वम् इत्युच्यते। अत्र सामान्य रूपेण परस्योत्ववचनम् इत्युक्तं वर्तते। अनेन ज्ञायते परस्य उत्ववचनम् इति छेदः भवति वा? यतोहि परोवरे परस्योत्ववचनम् इति वार्तिककारः वर्तते। अत्र परोवरेति इति परस्य अर्थात् अवरस्य, यतोहि परांश्च अवरांश्च अनुभवति इति विग्रहः। तो परस्य अर्थात् उत्तरपदस्य इत्यर्थश्चेत् क्रियते तर्हि अवरस्य अकारस्य उत्वे गुणे च कृते परोवर इति शब्दः निष्पद्यते। अथवा परस्य परशब्दस्य अन्तस्य, यतोहि अलोन्त्यस्य इति सूत्रं तत्र आयाति, अलोन्त्यस्य इति साहाय्येन परस्य परशब्दस्य अन्तस्य उत्वम् इति चेत् क्रियते तर्हि परफर इति स्यात्। परु अवर येन सति परोवर इति न स्यात्। अतः अत्र कैयटः कथयति एवं नास्ति, परस्य परशब्दस्य परस्य उत्ववचनम् इत्यत्र परस्योत्ववचनं वर्तते। तो परस्योत्व इत्यत्र परस्य ओत्ववचनम् इति छेदः कैयटेन कृतः वर्तते। तत्र एङ्गिपरूपे इति सूत्रेण पररूपे सति परस्योत्ववचनम् इति भवति। अतः परस्य परशब्दस्य अन्तस्य ओत्वं भवति, तेन परो अवर इति जायते। एङ्गः पदान्तात् इति सूत्रेण पूर्वरूपे सति परोवर इति शब्दः निष्पद्यते इति कैयटस्य कथनं। परस्य ओत्ववचनं परस्य परशब्दस्य अन्तस्य ओकारः निपात्यते इत्यर्थः। ततः एङ्गः पदान्तात् इति पूर्वैकादेशः एव रूपेण एतस्य व्याख्यानम् अत्र कैयटेन विहितं वर्तते। सामान्येन अत्र एतस्य विचारश्चेत् क्रियते तर्हि भ्रमः भवति। यतोहि परस्य अत्र यतोहि एवमेव अत्र परोवरेति परस्योत्वं प्रत्यय संयोगे निपात्यते एवमेव व्याख्यातवान् काशिकाकारोऽपि। अत्र एवं रूपेण एतस्य कैयट रीत्या व्याख्यानं यदा क्रियते तदैव परोवर इति शब्दस्य स्वरूपम् आयाति। अन्यथा तथा एतस्य विषये तत्र एतदेव कल्पनं स्यात्, परस्य उत्तरपदस्य आद्यस्य अकारस्य उत्वम् इति। किन्तु एवं रूपेण परस्योत्ववचनम् इति व्याख्यानं तत्र उचितं न प्रतिभाति। अतः कैयटोक्तं यद् व्याख्यानं तदेव शोभनं प्रतीयते। अग्रे तावत् एतस्मिन् विषये कश्चन विचारोऽपि वर्तते, यद्देवं परस्योत्ववचनम् इति प्राप्नोति। अर्थात् सूत्रे यद्वर्तते परोवरे परस्योत्ववचनम्, अत्र परस्योत्ववचनम् इति करणीयम्, परस्योत्ववचनम् इति वार्तिके करणीयं स्यात्। परस्योत्ववचनम् इति कथम्? भाष्यकारः अत्र प्रतिपादयति सकन्धु न्यायेन निर्देशः।
अर्थात परस्योत्तो वचनम इति निर्देशः सकन्धादिश पर रूपम वाच्यम इत्यस्य आकृति गणत्वा सकन्धादिगणे पाठम मत्वा परस्य ओत्तो वचनम इत्यत्र परस्योत्तो वचनम इति यह विचारः सः पररूपे सति भवति। यथा पूर्वस्माभिः पररूपे सति परस्योत्तो वचनम इति भवति। अथवा नैवं विज्ञायते परस्य ओत्वं निपात्यते इति कथं तर्हि परस्य शब्द रूपस्य आदेः उत्वं निपात्यते पराश्च अवराश्च अनुभवति परो वरिणः। अर्थात परस्य शब्द रूपस्य परस शब्द रूपस्य आदेः उत्वं निपात्यते पराश्च अवराश्च अनुभवति परो वरिणः। यथा पूर्वं विचारः सञ्जातः परस्य नाम परशब्दस्य क्षम्यतां परस्य नाम परस्य उत्तरपदस्य अवरस्य इत्यर्थः तस्य आदेः उत्वं निपात्यते। तो परस्य शब्द रूपस्य आदेः उत्वं निपात्यते तेन परोवरिति भवति। अत्र पराश्च अवराश्च अनुभवति परोवरिणः इति एव रूपेण क्रियते। तो अत्र भाष्यकारः अत्र द्विधा व्याख्यानं विदधाति। किन्तु परस्योत्तो वचनम् इति यत् वार्तिक ग्रन्थः यः वर्तते तत्र यदा सकन्धादिगणे पाठं मत्वा परस्य ओत्तो वचनम् इति पररूपं कृत्वा एवं व्याख्यानं विधीयते तत्रापि परोवर इति शब्दः अत्र स्यात्। किन्तु परस्योत्तो वचनम् इति क्लिष्टकल्पना भवति। यतो हि आकृतिगणेनापि तत्र परिकल्पनं क्लिष्टकल्पनमेव भवति। यतो हि तस्य साधुत्वम् आदाय। किन्तु यदा परस्य उत्तरपदस्य उत्तो वचनं तो परस्य यद् विहितं तत्तस्यादेर्वेद्यम् इति कृत्य आदेः पुरस्यते तत्र परस्य आदेः उत्तमं। तो परस्य उत्तरपदस्य यः आदिः अवरघटकः आकारः तस्य उत्तमं भवति। एवं रीत्या व्याख्यानं कर्तुं शक्यते। यथा अत्र भाष्यकारेण विहितं परस्य शब्दरूपस्य आदेः उत्तमं निपात्यते तेनापि परोवर इति शब्दः निष्पद्यते। एतस्य लौकिक विग्रहः परांश्च अवरांश्च अनुभवति इत्येव। किन्तु सूत्रेणैव तत्र प्रकृतिः निपात्यते इति कृत्वा परोवर इति शब्दादेव ख प्रत्यये कृते सति परावरिणः इति भवति। एवम् अत्र एतादृशं व्याख्यानं कृतं वर्तते। अत्र कैयटः एतद् विषये वदति परस्य इति अवर शब्दस्य आदेः अकारस्य तत्र आद्गुणः तत्र केचित् सामान्यनिपातनम् इच्छन्ति तेन ख प्रत्ययाभावे प्रयोगः उपपन्नः भवति। परोवर इति शब्दः तो ख प्रत्यय यतो हि ख प्रत्ययः संयोगशिष्टः तत्र तादृशः निपातः स्यात्। किन्तु क्वचित् परोवर इति शब्दः तत्र ख प्रत्ययाभावेपि दृश्यते इति कृत्वा अत्र यन्निपातनं वर्तते तत् सामान्येन वर्तते। अतएव अत्र कैयटः कथयति तत्र केचित् सामान्य निपातनम् इच्छन्ति तेन ख प्रत्ययाभावे प्रयोगः उत्पन्नो भवति पारोपर्यवित् इति पारंपर्यविच्छिन्नम् इति च। तेन परोवर इति शब्दस्य पारोपर्यवित् अर्थात परोवरस्य भावः पारोवर्यं पारोवर्यं वेत्ति इति पारोवर्यवित् एवं रूपेण अपि प्रयोगः दृश्यते इति कैयटः वदति केचित् इति कथनेन।
एवं परंपरा इति शब्दस्य प्रयोगः अपि स्वतन्त्रतया भवति, तद्विषये अपि कथितं वर्तते। अग्रेपि तत्र परंपरा शब्दे यद्य विचारः भवति, किन्तु यत् कैयटः प्रतिपादयति तद्विषये वदामः। अन्ये तु परंपरा शब्दम् अव्युत्पन्नम् आचक्षते इति कैयटः वदति। यदि परंपरा शब्दः अव्युत्पन्न शब्दः भवति, अन्ये तु परंपरा शब्दम् अव्युत्पन्नम् आचक्षते, तस्मात् स्वार्थे श्यञ् पारंपर्यम् इति भवति। परोवर्य विद इत्यस्य असाधुत्वम् आहुः। अत्र मतद्वैविध्यम्। केचन आचार्याः परोवर इति निपातनं ख प्रत्यय संयोग शिष्टम मन्यन्ते, केचन च तत्र तस्य असाधुत्वं स्वीकुर्वन्ति। अतः परोवर इति शब्दात् शे प्रत्यय कृते सति परोवर्ग्यम अथवा पारोवर्ग्यम या पारोपर्य विद इति यः प्रयोगः क्रियते वो रूपः सः असाधुः। कथमिति चेत् प्रत्यय संनियोगेनैव निपातनस्य युक्तत्वं मन्यमानाः। अत्र एतद् विषये तत्र मतद्वयमातम् आयातम्। तर्हि किं मतं ज्यायः? स्वतंत्र प्रयोगोपभवति अथवा संनियोग प्रत्यय संनियोगेनैव निपातनं भवति। अर्थात केचित् इति मतं सिद्धांत सम्मतम् आहुष्यत्, अन्ये तु इति मतं सिद्धांत सम्मतम्। एतद् विषये अत्र नागेशः प्रतिपादयति। मन्यमानः इति अतएव पराश्च अवराश्च पराश्च परतराश्च इत्यनादेशेनैव विग्रहः दर्शितः भाष्ये पारोवर्यवित् इति प्रयोगः निरुक्ते दृश्यते। अत्र नागेशः एवं न कथयति अयं सिद्धान्तः उचितः, अयं सिद्धान्तः उचितः, किन्तु एतस्य प्रयोगः केनापि शिष्टेन कृतः वर्तते इति कृत्वा सः असाधु इति न वक्तुं शक्यते। अनेन ज्ञायते यत् पारोवर्यवित् इति यः प्रयोगः सः असाधुः नास्ति, निरुक्तकारेण प्रयुक्तत्वात्। समाध्येतोः पारोवर्यवित् इत्यपि प्रयोगः स्वतन्त्रतया भवति इति वक्तुं शक्यते, न तु ख प्रत्यय संयोगशिष्ट एव एषः प्रयोगः इति अनेन आयातम्। अथ परंपरेति किं निपात्यते इत्यपि भाष्यकारः पृच्छति। अत्र निपातनं किं भवति? अग्रे भाष्यकारः वार्तिककारश्च प्रतिपादयतः परतराणां परंपरभावः, अर्थात पर इति पूर्वपदं, परतर इति उत्तरपदं, परान् परतरान् च अनुभवति इति लौकिक विग्रहवाक्यं। तत्र ख प्रत्यय संयोगशिष्टः एषः निपातः, अर्थात् निपातनं भवति परंपर इति। अतएव अत्र एतस्य वार्तिकस्य व्याख्यानं वदति भाष्यकारः, परतराणां परंपरभावः निपात्यते, पराश्च परतराश्च अनुभवति इति परंपरेणः। एवं अर्थात ख प्रत्यय भवति परतर इत्यनयोः स्थाने परंपर इति आदेशोऽपि भवति सूत्रेणैव। ख प्रत्ययस्य इन इति आदेशे अन्य सर्वं कृत्वा परंपरेणः इति प्रयोगः सम्पद्यते।
तो एवं एतस्य सूत्रस्य व्याख्यानं भगवता भाष्यकारेण अत्र विहितम्। अग्रे तावत् सूत्रं वर्तते समां समां विजायते। एतस्य सूत्रस्य विषये काशिकाकारः स्वीयं व्याख्यानं वदति समां समाम् इति वीप्सा, अर्थात समां समाम् इति पृथक् पदं नास्ति, अत्र पदं तु समाम् इत्येव वर्तते। वीप्सायां द्वित्वं भवति इति कृत्वा समां समाम् इति प्रयोगद्वयं जायते, अतएव समां समाम् इति वीप्सा। अत्र प्रकृतित्वेन कस्य ग्रहणम् इति जिज्ञासायां काशिकाकारः भवति सुबन्तसमुदायः प्रकृतिः, अर्थात समां समाम् इति सुबन्तसमुदायः वर्तते, स समुदाय एव अत्र एतस्य ख प्रत्ययस्य प्रकृतिः भवति। विजायते इत्यस्य किं तात्पर्यं? गर्भं धारयति इत्यर्थः। विजायते गर्भं धारयति इति प्रत्यार्थः इति वदति। तो गर्भधारणेन सकलापि समा व्याप्यते इति अत्यंत योगे अत्यंत संयोगे अत्र द्वितीया अत्र वर्तते। समां समां विजायते समां समीना गौः समां समीना वडवा इति प्रयोगः अत्र जायते। अत्र समां समाम् इत्येव प्रकृतिः, समां समा इत्यस्मात् यः ख प्रत्ययस्य एन इति आदेशे समां समीना गौः भवति। अत्र एवं समां समां समीना वडवा भवति। अत्र यह समां समाम् इति समुदायः तत्रैव अत्र ख प्रत्यय कृते सति एवं भवति। अत्र प्रश्नः भवति यदा ख प्रत्ययः इति स्यात् प्रातिपदिक संज्ञायां जातायां सुपो धातु प्रातिपदिको अत्र लुक् सति अत्र समासमीनः इति स्यात्। समां समासीनः इति रूपं कथं स्यात् इति काचन जिज्ञासा भवितुमर्हति। अत्र एतस्मिन् विषये उच्यते काशिकाकारेण पूर्वपदे सुपः अलुग् वक्तव्यः इति वार्तिकम्। अर्थात् पूर्वपदे सुपः अलुग् भवति। अत्र एतस्मिन् विषये केचित् इत्यादिना काशिकाकारः एकं भिन्नं मतं प्रस्तौति। समायां समायां विजायते इति विगृह्णन्ति, केचित्तु समायां समायां विजायते इति विगृह्णन्ति, गर्भमोचने विजनिः वर्तते इत्याहुः। तेषां पूर्वपदे यलोपमात्रं निपात्यते। समायां समायाम् इत्यत्र केवलं यकार लोपः क्रियते, अनन्तरं दीर्घे सति समाम् इति जायते पूर्वपदे। परिशिष्टस्य अलुग् वक्तव्यः। एवं काशिकाकारः एतस्य व्याख्यानं वदति। अग्रे तावत् काशिकाकारः पुनः कथयति अनुत्पत्तौ उत्तरपदस्य च वा यलोपः वक्तव्यः। अनुत्पत्तौ उत्तरपदस्य च तथा उत्तरपदस्य अनुत्पत्तौ यकारलोपः विकल्पेन भवति। तेन समां समां विजायते समायां समायां वा विजायते इति विग्रहे अत्र समां समासीनः एवं समां समा तत्र एवं रूपेण समां समासीनः इति उभयत्र भवति। यतो हि यदा ख प्रत्ययः भवति ख प्रत्यय कृते सति उत्तरपदस्य
पूर्वपदस्य तु अलुग् भवति, उत्तरपदस्य च लुग् भवति इति कृत्वा रूपं तु समासेन, किन्तु अत्र विग्रहद्वयं समां समां विजायते इति कस्यचित् मते, समायां समायां विजायते इति अन्यस्य मते एवं रूपेण अत्र काशिकाकारेण अपि मतद्वयम् अत्र दर्शितम्। भाष्यकाराः तद्विषये किं विचारयति तावत् वयं पश्यामः। भाष्यकारः कथयति समां समीनागौः सुपो धातु प्रातिपदिकयोः इति सुब्लुक् प्राप्नोति, अर्थात् समां समां विजायते इति विग्रहे यदा ख प्रत्ययः भवति तद्धितान्तत्वात् प्रातिसंज्ञायां जातायां सुपो धातु प्राति सुब्लुकि सति समासमीनः इति रूपं स्यात्, समां समीनः इति रूपं न स्यात् इति जिज्ञासा या प्रश्नः भवति। समाधानं वदति वार्तिककारः, समां समां विजायते इति यलोपवचनात् अलुग विज्ञानम्, समां समां विजायते इति यलोपवचनात् अलुग विज्ञानम् अर्थात् अलुग भवति। यलोपस्य कथनात् अत्र अलुग भवति। यदयं यलोपम शास्त्र ज्ञापयति आचार्यः अत्र लुग् न भवति इत्यर्थः। अत्र समायां समायां विजायते इत्यस्य काचन पूर्वं चर्चा न कृता वर्तते। समां समां विजायते इति यलो वचनात् अलुग् विज्ञानम् इति वार्तिकमेव अत्र पठति। एतस्य यद् व्याख्यानं भगवतः भाष्यकारस्य वर्तते, समां समां विजायते इति यलोपवचनात् अलुग् विज्ञानं भविष्यति यदयं यलोपं शास्त्र ज्ञापयति आचार्यः न अत्र लुग् भवति। किन्तु समां समां विजायते यदा एवं रूपेण वयं विग्रहं कुर्मः तर्हि यकारस्य तु स्थितिरेव नास्ति। तर्हि कथम् अत्र वार्तिककारेण यलो वचनात् अलुग् विज्ञानम् इत्युक्तं वर्तते। वयमत्र कैयट ग्रन्थं पश्यामः। कैयटः पूर्वं कथयति विजायते इति शब्दस्य अर्थः कः पूर्वम् इति ज्ञातव्यं वर्तते। सः कथयति विजायते नाम प्रसूयते इत्यर्थः। तर्हि विग्रहः कीदृशः स्यात्? समायां समायाम् इत्यस्मात् पदसमुदायात् प्रत्ययः वचनात् भवति, तद्धितान्तत्वात् प्रातिपदिकत्वे सति तदवयवस्य उत्तरपदवत् पूर्वपदेऽपि सुपः लुक् प्राप्तः यलोपवचनात् न भवति। याटः सुभक्तत्वात् सुब्लुकैव यलोपे सिद्धे सूत्रे लोपवचनं नियमार्थं यकारस्यैव लोपः भवति न तु सर्वस्य प्रत्ययस्य इत्यर्थः। तात्पर्यं किम्? यतोहि याडापः इति सूत्रेण यः याटागमः सः गसिंगसोः यागिन् विभक्तिषु परेषु भवति इति कृत्वा अत्र यदा सुब्लुग् भवति तन्निमित्तकत्वाद् याडः अपि अत्र लोपः स्वयमेव स्यात्। पृथक्तया यलोपविधानस्य किं प्रयोजनम् इति जिज्ञासायाम् अत्र कैयटः प्रतिपादयति यत् यलोपवचनं नियमार्थम् यकारस्यैव लोपः भवति न तु सर्वस्य प्रत्ययस्य इति अनेन रूपेण तस्य व्याख्यानं कृतं वर्तते। तेन अत्र न कश्चन दोषः। समां समां विजायते इति यलोपवचनात् अलुग् विज्ञानम् इति चेत् उत्तरपदस्य लुग् वचनम् इति अन्यद् वार्तिकं वर्तते। अर्थात् समां समां विजायते इति यलोपवचनात् अलुग् विज्ञानम् इति चेत् उत्तरपदस्य लुग् वक्तव्यः। उत्तरपदस्य यलोप निमित्त निपातनात् उत्पूर्वपदस्य उत्तरपदेऽपि लुग् न प्राप्नोति इति कृत्वा उत्तरपदस्य लुग् वक्तव्यः पृथक्तया इति कस्यचित् आक्षेपः। तत्र
वार्तिककारः कथयति सिद्धं तु पूर्वपदस्य लोपवचनात् अर्थात् सिद्धमेव कथं पूर्वपदस्य लोपः वक्तव्यः पूर्वपदस्य लोपः वक्तव्यः इत्युक्ते उत्तरपद तत्र पूर्वपदस्य केवलं यलोपः भवति उत्तरपदस्य तु यथा प्राप्तं सर्वस्य विभक्ति प्रत्ययस्य लोपः भवति इत्यर्थः तो सिद्धमेत कथम पूर्वपदस्य यलोपो वक्तव्यः तेन पूर्वपदे एव यलोप निपातनात् आमः श्रवणं भवति उत्तरपदे तु सुलुः भवत्येव इत्तात्पर्यम् आयाति इति तु एकं समाधानम् अपरमपि समाधानं वर्तते भाष्यकारस्य अनुत्पत्तौ उत्तरपदस्य वा वचनम् समाम समाम विजायते समायाम समायाम विजायते इति वाक्ये पूर्वोत्तरपदयोः वा यलोपः वक्तव्यः तेन द्वैरूप्यं भवति अनुत्पत्तौ तेन समायाम समायाम अत्र यकार लोपे समाम समाम विजायते इति जायते एवं रूपेण अधिकरणत्वेन अत्र विवक्षा कृता वर्तते इति इत्यपि विचारः कश्चन आगतः सामान्य रूपेण सिद्धान्ततया अयमेव विचारः भवति यत् भाष्यकारस्य यथा व्याख्यानं वर्तते समायां समायां विजायते इति व्याख्यानं पूर्वपदस्य यकारस्य लोपः उत्तरपदस्य सर्वस्य लोपः तेन समां समा इति यः समुदायः तत्र ख प्रत्यय कृते सति समां समीनः इति प्रयोगः सिद्ध्यति अत्र काशिकाकारः यः समां समां विजायते इति विग्रह मत्वापि समां समीनः पूर्वपदस्य अलुक एवं रूपेण व्याख्यानं कृतवान् तस्य किं तात्पर्यं वर्तते तद् व्याख्यानं किं भाष्यसम्मतं भाष्यस्य भाष्यकारेण असम्मतं वा वर्तते अत्र एवं विचारः भवति यत् यदा समायां समायमिति वीप्सा स्वीक्रियते तर्हि समां समां विजायते इत्यपि भवति यदा अधिकरणत्वेन विवक्षा क्रियते तदा समायां समायां विजायते इति भवति तत्र द्वितीयंत अर्थात कर्म विवक्षायां समायं से विजायते इत्यत्र अत्र पूर्वपदस्य विभक्तेः अलुक् भवति सर्वथा समायां समायां विजायते इति यदा विग्रहः स्वीक्रियते तदा पूर्वपदस्य यकारस्य लोपः उत्तरपदस्य सर्वस्य लोपः तेन समां समा इत्यत्र ख प्रत्यय समां समीनः सर्वत्र समां समीनः इत्येव अयं प्रयोगः सिद्ध्यति इति भाष्यकैयटयोः व्याख्यानेन इत्थं प्रतीयते अग्रे तावत् सूत्रं वर्तते आगवीनः आगवीनः इति सूत्रविषये काशिकाकारः वदति आगवीनः इति निपात्यते कथं निपात्यते आंग पूर्वात गोः तो गोरांग पूर्वात आ तस्य गोः प्रतिदानात् कारिणि खः प्रत्ययः निपात्यते अर्थात अत्र आंग पूर्वक गो शब्दः वर्तते तेन आ गो इति एवं रूपेण तो आ तस्य गोः प्रतिदानात् कारिण इति विषये अत्र ख प्रत्ययस्य निपातनं भवति तेन अत्र ख प्रत्ययशति अत्र अवादेशे आगवीनः इति प्रयोगः भवति आगवीनः कर्मकरः यः गवाभृतः कर्म करोति आ तस्य गोः प्रत्यर्पणात् यह
गवा भृतः कर्म करोति तस्य गोः प्रत्यर्पणात् सः आगवीनः इति संज्ञां लभते इति एतस्मिन् विषये काशिकाकारः कथयति। एतस्य व्याख्यानं पदमञ्जरीकारः विदधाति। गोशब्दान्तात् आङ्पूर्वात् प्रातिपदिकात् प्रतिदान अर्थे अत्र ख प्रत्ययः भवति। एवं रूपेण एतस्य व्याख्यानं पदमञ्जरीकारोऽपि करोति। पश्यामस्तावद् वयं भाष्यग्रन्थं। भाष्यकारः अत्र किं वदति? आगवीन इति निपात्यते इति भाष्यस्य प्रथमं कथनं वर्तते। अत्र कैयटः एतद्विषये स्वीयं प्रश्नम् उत्थापयति। का अत्र आगवीनः इति सिद्धः शब्दः। तत्र एतस्मिन् सिद्धशब्दे कियान् भागः प्रकृतिः, कियान् भागः प्रत्ययः इति प्रश्नः। का प्रकृतिः, कः प्रत्ययः, कः प्रत्ययार्थः इति प्रश्नत्रयं जायते। भाष्यकारः अथ च वार्तिककारः एतद् विषये वदतः गोः आङ्पूर्वात् तस्य गोः प्रतिदानात् कारिणि ख, अर्थात आङ्पूर्वकः यः गो शब्दः सः एतस्य शब्दस्य प्रकृतिः। गोः इति स्वरूपं वर्तते। तो यः एवं भूतः कर्मकरः तस्य गोः प्रतिदानं भवति। प्रतिदानात् कारिणि ख प्रत्ययः निपाते। कारिणि अर्थात गो विषयक कर्म कर्तरि विषये अत्र ख प्रत्ययः निपातते। तस्य गो प्रतिदानात् कर्मकारी आगवीनः कर्मकरः। तो एवं आङ्पूर्व गो शब्दात् अत्र ख प्रत्यय कृते सति आगवीनः इति प्रयोगः सिद्ध्यति। तस्य अर्थः भवति कर्मकरः। अयं विषयः कैयटेन विस्तीर्यते। यः गवा भृतः आगोः प्रत्यर्पणात्, अर्थात यावत् गोः प्रत्यर्पणं तस्मै न भवति तावत् कर्म करोति सः आगवीनः उच्यते। कश्चन एवं भूतः जनः कस्यचित् गृहे गत्वा गवां पोषणादिकं तेषां सेवां विदधाति। तत्र सः तावत् कर्म करोति यावत् गोः प्रत्यर्पणं तस्मै न क्रियते। तो एवं भूतः कश्चन यः कर्मकरः सः आगवीनः कथ्यते। अत्र आङ् गो शब्दयोः आङ् मर्यादा विभिद्योः इत्यव्ययीभावे ह्रस्वते च कृते ख प्रत्ययः निपात्यते। अर्थात आङ् पूर्वक गो शब्देन पूर्वम् अव्ययीभाव समासः अनन्तरं ह्रस्वः गु इत्यवस्थायाम् अत्र ख प्रत्ययः ईन आदेशः गुणे अवादेशे कृते सति आगवीनः इति प्रयोगो भवति। एवं अत्र एतद्विषये निष्पादयति प्रतिपादयति कैयटः। नागेशभट्टः तस्मिन् विषये किमपि नूतनं न लिखति। कैयटग्रन्थमेव पोषयति। अग्रे तावत् सूत्रं वर्तते शालीन कौपीने अधृष्टाकार्ययोः इति सूत्रं वर्तते। अत्र काशिकाकारः वदति शालीन कौपीन शब्दौ निपात्येते यथासंख्यम् अधृष्टे अकार्ये च अभिधेये। अर्थात अधृष्टे अर्थे शालीन इति शब्दः निष्पाद्यते, अकार्ये चार्थे कौपीन इति शब्दः निपात्यते।
अधृष्टः नाम अप्रगल्भः, अकार्यं नाम अकरणार्हं विरुद्धम् इत्यर्थः। तो शालीन कौपीने अधृष्टाकार्ययोः पर्यायो भवतः। एतौ यथा कथंचित् व्युत्पादयितव्यौ एवं अत्र एतस्य स्वरूपं वर्तते। तो शाला प्रवेशनम अर्हति इति शालीना, एतस्य शालीना इत्यस्य विग्रह अत्र क्रियते। शाला प्रवेशनम अर्हति, वस्तुतः अत्र शालाम अर्हति इति प्रयोगः। प्रवेशनम इति तत्र शाला शब्दस्य अत्र अर्थः भवति लक्षणया, शाला प्रवेशनम अर्हति इति शालीना। एवमेव कूपा, तत्र कूप कौपीन शब्दस्य प्रकृतिः भवति कूप इति, किन्तु कूप शब्दः अत्र वर्तते कूपावतार अर्थे। तो कूपम नाम कूपावतारः, कूपावतारम अर्हति इत्यर्थे अत्र खय प्रत्ययः भवति। उत्तर पदस्य तो उभयत्र लोपः भवति निपातनात्। शालायाः प्रवेशनम् इति शाला प्रवेशनम्, कूपस्य अवतारः इति कूपावतारः, शाला प्रवेशनम् अर्हति कूपावतारम् अर्हति इति विग्रहे अत्र खय प्रत्यय कृते सति अत्र शालीनः कौपीनः इत्यादि इति प्रयोगः सिद्ध्यन्ति इति अत्र व्याख्यातवान् काशिकाकारः। अग्रे तावत् भाष्यकारः एतद् विषये किं वदति पश्यामस्तावत्। किं यः शालायाम् अधृष्टः सः शालीनः, कूपे वा यत् अकार्यं तत् कौपीनम् इति जिज्ञासा वर्तते। अर्थात् तत्र शालीन शब्दस्य प्रयोगः कथं भवति। केवलं शालायां यः अधृष्टः अन्यत्र सर्वत्र धृष्टः सः शालीनो वा, या सर्वत्र अधृष्टः सः शालीनः। कूपे वा यत् अकार्यं करोति अन्यत्र सर्वत्र सुकार्यं करोति सः कौपीनः, यः सर्वत्र अकार्यं करोति सः कौपीनः वा इति जिज्ञासया एवं भूतः प्रश्नः वर्तते। किं यः शालायाम् अधृष्टः सः शालीनः, कूपे वा यत् अकार्यं तत् कौपीनम्। भाष्यकारः कथयति नेत्या, अर्थात एवं अत्र शालीन शब्दस्य कौपीन शब्दस्य व्याख्यानं नास्ति। तर्हि किमस्ति उत्तरपदलोपः अत्र द्रष्टव्यः। अत्र उत्तरपदलोपः वर्तते। अर्थात केवलं शाला शब्दः केवलं कूप शब्दः नास्ति। अत्र शाला शब्दः केवलं तत्र एकाकी नास्तस्य, तेन सह कश्चन अन्योपि शब्दः संयुक्तः वर्तते। एवं कूप शब्दोपि एकाकी नास्ति, तस्मात् तेन सह अपि कश्चन अन्योपि शब्दः सम्बद्धः वर्तते। यथा शाला प्रवेशनम् इति शब्दः, शालायाः प्रवेशनम् इति शाला प्रवेशनम्। एवं कूपस्य अवतारः अवतरणम् इति कूपावतरणम्। तो शाला प्रवेशनम् अर्हति यः अधृष्टः सः शालीनः, कूपावतरणम् अर्हति अकार्यं तत् कौपीनम्। तो एवं रूपेण अत्र ख प्रत्यय कृते सति अत्र उत्तरपदस्य लोपः भवति। तेन शालीनः कौपीनः इत्यादि एते प्रयोगाः अत्र सिद्ध्यन्ते। अत्र प्रश्नः भवति यत् यदा एवं भूता परिकल्पना क्रियते तर्हि शालाकूप शब्दयोः
मुख्यार्थत्वम आश्रितम भवति। तो शालायाम अधृष्टः अन्यत्र धृष्टः यथा पूर्वमस्माभिः कूपलंघने लंघनम अकार्यम अन्यत्र सर्वत्र सुकार्यम इति स्वरूपम स्यात्। यदा उत्तरपद लोप विषये चिंतनं वर्तते तथा लोक प्रसिद्धार्थानुवादेन साधुत्वान्याख्यानात् अधृष्टा कार्य मात्रे च कशालीन कौपीन शब्दयोः प्रयोगः दृश्यते। तत्र वृत्ति विषये शालाकूप शब्दौ तत्कर्मिकायां क्रियायां वर्तेते। अतः गम्यमानार्थत्वात् एतेषाम् अप्रयोगः अत्र उत्तरपदलोपे सत्ये प्रयोगः भवति। शाला प्रवेशनम् अन्यत्र प्रागल्भ्याभावात् आसादयितुम् अशक्यत्वात् अत्र शाला प्रवेष्टुम अर्हति। अर्थात यादृशम अधृष्टम शाला प्रवेशने आवश्यकं वर्तते तादृशम अधृष्टम तस्य स्वरूपं स्वभावो वा स्यात् इति शालेन शब्दस्य स्वरूपं वर्तते तस्य तात्पर्यम् आयाति। एवं कूपावतरणम् इति विषयेपि कैयटः प्रतिपादयति यत् अकार्यं तत्प्रच्छादनीयत्वात्। अर्थात पूर्ण रूपेण स्वेन्द्रियाच्छादन विना कूपावतरणम् अकार्यं भवति इति कृत्वा सर्वदैव तत्र इंद्रिय गोपनम् आवश्यकम् इति कृत्वा अन्यथा तत्सर्वमपि कार्यम् अकार्यं भवति इति तस्य तात्पर्यम्। यदकार्यं तत्प्रच्छादनीयत्वात् कूपावतरणम् अर्हति अकार्ययोग्यत्वाच्च पुरुषलिङ्गमपि कौपीन विच्यते तत्साहचर्याच्छादनमपि कौपीनम् एवं रूपेण कैयटः व्याख्याति। अथवा आकार्य शब्दे करोति ही क्रिया सामान्य वचनः तेन अदृष्टत्वात् लज्जा हेतु दर्शनत्वात् पुरुषलिंगम कौपीनम अपृश्यत्वाच तत् आच्छादनम एवं रूपेण कौपीन शब्दस्य अत्र तत्र मूत्रेन्द्रियाच्छादन वस्त्रादिकम् एतस्य ग्रहणं भवति इति प्रतिपादितवान् कैयटः। एवं रूपेण अतीव सूक्ष्मतया विवेचनम् अत्र भगवतः भाष्यकारस्य तद्व्याख्यातुः कैयटस्य नागेशस्य वर्तते। अत्र समयस्य विरामस्य सत्वात् अत्र विरम्यते। सर्वेभ्यो नमः। जयतु संस्कृतं, जयतु भारतम्।